on your right knee. शङ्कराचार्यमध्यमाम् अस्मश्रीगुरुपर्यन्ताम् वन्दे गुरुपरम्पराम्। अभावितः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा विस्मरेत् पुण्डरीकाक्षम् समाह्याभ्यन्तरश्रुतिः। आवाहनम् नारायणम् पद्मभवम् वसिष्ठम् शक्तिम् च तत्पुत्रपराशरम् च व्यासम् शुकम् गौडबलम् महान्तम् गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य मधुरैर्वहारम् सदा वसन्तम् हृदयारविन्दे भवम् भवानी सहितम् नमामि। आराधिक्यम् समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आचमनीयम् समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। प्रसन्नवदनं ध्यायेत् सर्वविघ्नाभिशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेजैर्घृतं स्मरामि। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः। ॐ श्रीयमामहेश्वराभ्यां नमः। ॐ श्रीवाणीर्निर्भाभ्यां नमः। सीतारामाभ्यां नमः। ॐ श्रीशिवन्दराभ्यां नमः। ॐ श्रीअन्तिवृक्षाभ्यां नमः। दुर्गायै नमः। गणपतये नमः। क्षेत्रपालाय नमः। मातृभ्यो नमः। पितृभ्यो नमः। गुरुभ्यो नमः। आचार्येभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ब्रह्मा शिवो मे अस्तु सदा शिवो समर्पयामि। अथ महाभिषेके विनियोगः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवायुं स्वस्तनोभिः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये। क्षन्तस्तमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वन्माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोजानमवहिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि तमन्तात्। आचार्येभ्यो नमः। प्रारम्भकाल समूहोत्तमस्तु भवन्तो आरम्भकास्नावजिह्ये। ॐ दधिग्रावण्णो अकारिणं जग्नारश्वस्य वायनः रभिनामचारिरत्रण आयोगं शिलारिषत् विदुस्नानं समर्पयामि। वामदेवाय नमो ज्येष्ठाय नमश्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः। शुद्धवज्रस्नानं समर्पयामि हृतेन स्नावजिह्ये। ॐ शुक्रमधिज्योतिषतेजोदेवोऽस्वितोत्तनाविच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः हृस्तानं समर्पयामि। अघोरेभ्यो दिघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशक्तेभ्यो नमस्ते स्तुरुद्ररूपेभ्यः
शुद्धादिस्नानं समर्पयामि मधुना स्नापयिष्ये ॐ मधुवादारतायते मधुक्षरं दशन्धवः आध्येर्नस्तन्तोषधेः मधुनक्तमुतोषधे मधुमत्पार्थिवं रजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सोऽर्घ्यः आध्यैर्चापो भवन्तु नः मधुस्नानं समर्पयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् शुद्धोदकस्नानं समर्पयामि शर्करया स्नापयिष्ये ॐ स्वादुःपवसु दिव्याय जन्मने स्वादुन्द्राय सहवेदनाम्ने आदरमित्राय वरुणाय वायवे बृहस्पतये प्रथमारुद्राय कृष्णस्य अनुष्टच्छन्दः अघोरऋषिः अमृतानुष्टच्छन्दः श्रीसङ्कर्षणमोदिस्वरूपो योऽसावारित्यः त्रयातीतः तमवस्थात्रयातीतः सङ्कालत्रयातीतः तं मूलाधारस्थितोऽपि नित्यं तं शक्तित्रयात्मकः तां योगिनोऽध्यायन्ते नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्तं चन्द्रमास्तं ब्रह्मभोर्भवस्वरो गणादें पूर्वमच्चाद्यवर्णादें स्तदन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे शीरञ्च मे लयश्च मरुदञ्च मे मृदञ्च मे यक्ष्वञ्च मे नामयश्च मे देवादश्च मे भोष्णश्च मे वाग्ने बलश्च मे आदिजो मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुदुग्रहाश्च मे दिग्राह्याश्च महीन्द्राग्नश्च मे वैश्च मे ग्रहाश्च मे ददश्च मे पुनोडाशाश्च मे भजताश्च मे वृथश्च मे सुराकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मेश्च मेधश्च मे पृथिवी च मे दिदिश्च मे दुदिश्च मे च मे नवविंशतिश्च मे एकत्रविंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारि विंशश्च मे अष्टाचत्वारिंशश्च मे चतुश्चतुश्च नोऽर्थायव्यश्च भुवनश्चाधिपतिश्च शिलादेवहोर्मनज्ञ ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय सब गाएं शिवाय नमः शिवाय नमः शिवाय नमः ॐ नमः शिवाय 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 नमः
सब गाएं ॐ नमः शिवाय ॐ नमः शिवाय बोलो बोलो सब मिल बोलो ओम नमः शिवाय सब गाएं बोलो नमः शिवाय बोलो बोलो सब मिल बोलो ओम नमः शिवाय बोलो सबने बोलो ॐ नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय